सर्पविषनिवारकः मन्त्रः। सुधामपुरग्रामे सञ्जयः नाम कश्चित् सामान्यः कृषकः आसीत्। सः स्वस्य अल्पे अपि क्षेत्रे श्रमेण कृषिं कुर्वन् जीवनं करोति स्म। कृषितः यः आयः भवति ततः तदीयं कुटुम्बजीवनं निर्बाधं प्रचलति स्म। तथापि तस्य जीवने असन्तोषः एव अधिकः आसीत्। सर्पविषनिवारकः मन्त्रः ज्ञातव्यः इति तस्य महती इच्छा आसीत्। बहुत्र अन्वेषणेन अपि तादृशमन्त्रस्य उपदेष्टा कोऽपि न लब्धः तेन। कदाचित् सञ्जयः बन्धुगृहं गतवान् आसीत्। तत्रापि सः बान्धवान् उद्दिश्य सर्पविषनिवारकमन्त्रः ज्ञातव्यः इति मम महती इच्छा अस्ति। भवतां ग्रामे तादृशः सर्पविषनिवारकमन्त्रज्ञः कोऽपि अस्ति वा इति विचारितवान्। तदा कश्चित् बन्धुः उक्तवान्, मम ज्ञानानुसारम् अस्माकं ग्रामे परितः विद्यमानेषु अन्येषु ग्रामेषु वा तादृशः मन्त्रज्ञः कोऽपि नास्ति। तादृशं मन्त्रं सन्न्यासिनः परिव्राजकाः वा जानन्ति। अतः भवान् सन्न्यासिनं परिव्राजकं वा यदि शरणं गच्छेत् तर्हि सर्पविषनिवारकमन्त्रं ज्ञातुं शक्नुयात् इति उक्तवान्। तदारभ्य सञ्जयः सन्न्यासिनां परिव्राजकानां च अन्वेषणम् आरब्धवान्। सञ्जयः कदाचित् स्वक्षेत्रे जूर्णं वर्धितवान् आसीत्। प्रवृद्धस्य जूर्णस्य फलभरितानि कणिशानि नयनानन्दकराणि आसन्। दिने पक्षिभ्यः, रात्रौ पशुभ्यः च फलं रक्षितुं सः क्षेत्रे एव वितानं निर्माय तत्रैव अहर्निशं वसन् रक्षणं कुर्वन् आसीत्। एकस्मिन् दिने सायंकाले स्वक्षेत्रस्य समीपे गच्छन्तं कञ्चित् परिव्राजकानां समूहं दृष्टवान् सञ्जयः। मम इच्छायाः पूरणस्य समयः सन्निहितः इति चिन्तयन् सञ्जयः सन्तोषेण तेषां समीपं गत्वा तेषां मध्ये विद्यमानम् उन्नतं दीर्घश्मश्रुलम् आजानुबाहुं कञ्चित् परिव्राजकं नमस्कृत्य, श्रीमन्, कृपया भवान् मां सर्पविषनिवारकमन्त्रं बोधयतु इति प्रार्थितवान्। परिव्राजकः सकृत् सञ्जयं नखशिखान्तं दृष्ट्वा, भोः, सूर्योदयसमये मध्याह्नसमये वा पाठ्यन्ते चेत् एव मन्त्राः सिद्ध्यन्ति। अधुना तु अन्धकारः प्रसरन् अस्ति। एषः युक्तः समयः न। अद्य रात्रौ भवतः क्षेत्रे उषितुम् अवकाशः दीयते चेत् श्वः प्रातः अहं भवन्तं मन्त्रं बोधयिष्यामि इति उक्तवान्। सञ्जयः सन्तोषेण एतत् अङ्गीकृतवान्। भवन्तः सर्वे अद्य मम क्षेत्रे एव वासं कुर्वन्तु इति तान् सर्वान् विनयेन निवेदितवान् च। ते कानिचन तत्त्वपदानि गायन्तः यथेष्टं जूर्णकणिशानि खादित्वा अवशिष्टं सर्वं तत्रैव विकीर्य निश्चिन्ततया निद्रां कुर्वन्तः। यद्यपि बहुजूर्णः नष्टः तथापि प्राप्स्यमाणं मन्त्रस्य अध्ययनस्य अवकाशं स्मरन् सञ्जयः हानिं न गणितवान् एव। प्रत्युत महान्तं सन्तोषम् एव प्राप्तवान् सः। रात्रौ निद्रा अपि न प्राप्ता तेन। प्रभाते सर्वे परिव्राजकाः उत्थाय त्वरया ततः प्रस्थितवन्तः एव। तद्दृष्ट्वा सञ्जयः तेषां पृष्ठतः धावन् तं दीर्घश्मश्रुलं परिव्राजकम् उद्दिश्य, श्रीमन्, सर्पविषनिवारकः मन्त्रः भवता न बोधितः इति उच्चैः उक्तवान्। तदा सः परिव्राजकः कोपेन, जोगी आया, जवार खाया, उठो जाओ इति वदन्
बलात् तस्य स्कन्धे प्रहृत्य ततः गतवान् एव। एषः एव सर्पविषनिवारकः मन्त्रः इति मत्वा सञ्जयः सन्तोषेण पुनः पुनः मनसि तदेव वाक्यम् उच्चारयन् गृहं गत्वा पत्नीम् उक्तवान् यत् परिव्राजकः कश्चित् मां सर्पविषनिवारकं मन्त्रं पाठितवान् इति। एषः विषयः तस्य पत्न्याः द्वारा ग्रामस्थैः सर्वैः ज्ञातः। ततः मासाभ्यन्तरे ग्रामे कञ्चित् सर्पः दष्टवान्। तदा तस्य बान्धवाः चिन्ताक्रान्ताः अभवन्। एतत् दृष्ट्वा कश्चित् सञ्जयः सर्पविषनिवारकं मन्त्रं जानाति, अतः भयं मास्तु, वयम् एतं तस्य समीपं नेष्यामः इति उक्तवान्। पश्चात् तं सर्पदंशनयुक्तं जनाः सञ्जयस्य समीपम् आनीतवन्तः। सञ्जयः किञ्चित् कालं मन्त्रं मनसि एव जपितवान्। अनन्तरं सर्पदंशनयुक्तं जनं भुजे सम्यक् प्रहृतवान्। तेन सह सर्पदंशयुक्तः अनुक्षणम् उत्थाय उपविष्टवान्। एतस्मात् परिव्राजकेन बोधिते मन्त्रे सञ्जयस्य ग्रामजनानां च विश्वासः आगतः। तदनन्तरं यं कमपि सर्पः दशति चेत् जनाः तं सञ्जयसमीपम् एव आनयन्ति स्म। मन्त्रकथनस्य अनन्तरं सः स्वस्थः च भवति स्म। कालक्रमेण सञ्जयः परितः सर्वेषु ग्रामेषु प्रसिद्धः अभवत्। तस्य साहाय्येन ये स्वस्थाः भवन्ति स्म ते यथाशक्ति धनरूपेण धान्यरूपेण वा तस्य साहाय्यं कुर्वन्ति स्म। एतेन गच्छता कालेन सञ्जयस्य आर्थिकस्थितिः अपि उत्तमा अभवत्। सञ्जयः स्वक्षेत्रस्य समीपे एव नूतनं क्षेत्रं क्रीतवान्। स्वस्य लघुकुटीरस्य स्थाने उत्तमं गृहं निर्मितवान्। स्वपुत्रीं पार्श्वग्रामस्य धनिकपुत्राय दत्त्वा विवाहम् अपि निर्वर्तितवान्। सः महान् धनिकः जातः चेत् अपि यथा पूर्वं परिश्रमेण कृषिकार्यं करोति स्म। यथाशक्ति ग्रामजनानां साहाय्यम् अपि कुर्वन् सः आनन्देन जीवनं यापयन् आसीत्। एवं सति कदाचित् दूरप्रदेशवासी तस्य बाल्यमित्रं कृष्णः तदीयं गृहम् आगतवान्। सः अपि मित्रस्य कीर्तिं श्रुत्वा सन्तुष्टः सन् तेन मेलितुम् आगतवान् आसीत्। सप्ताहं यावत् तौ बाल्यजीवनं स्मरन्तौ अनन्तरकालस्य जीवनस्य सुखदुःखानां विनिमयं कुर्वन्तौ विविधेन वार्तालापेन कालं यापितवन्तौ। प्रतिगमनात् पूर्वं कृष्णः कदाचित् सञ्जयम् उक्तवान्, परोपकारं कुर्वन् एव भवान् किञ्चित् धनं सम्पादयन् अस्ति इति विषयः तु श्लाघनीयः एव। परिव्राजकेन पाठितः मन्त्रः कः इति ज्ञातुं मम महती इच्छा। सः मन्त्रः कः इति कृपया वदतु इति। तत्र किं वा रहस्यम्? जोगी आया, जवार खाया, उठो जाओ इत्येव सः मन्त्रः इति उक्तवान् सञ्जयः। तच्छ्रुत्वा कृष्णः उच्चैः हसन्, एषः एव वा सर्पविषनिवारकः मन्त्रः? सः परिव्राजकः भवन्तं वञ्चितवान् अस्ति। सः प्रायः औत्तराहः स्यात्। योगी आगतवान्, चूर्णं खादितवान्, उत्तिष्ठ गच्छ इत्येव तस्य अर्थः। ते भवतः क्षेत्रे यथेष्टं चूर्णं खादित्वा एव गतवन्तः खलु? ते कमपि मन्त्रं न जानन्ति स्म। अतः एव भवान् तर्जयेत् इति भीत्या एव ते कोपेन भवन्तं यथा उक्त्वा गतवन्तः सन्ति। धान्यनाशं दृष्ट्वा अपि भवान् कोपं न प्राप्तवान् यत् ततः तैः ज्ञातं यत् भवान् नितरां सज्जनः इति।
भवतः सज्जनतायाः दुरुपयोगः स्वीकृतः तैः इति उक्तवान्। मित्रं कृष्णः कदापि असत्यं न वदति। एवं तर्हि परिव्राजकेन पाठितः मन्त्रः न। तेन यत् पाठितं तदेव स्मरता मया कृतं सर्वम् आडम्बरमन्त्रम् एव। अहं सर्वान् वञ्चितवान् अस्मि इति चिन्तयन् सञ्जयः खिन्नः अभवत्। ततः सप्ताहानन्तरम् एव कञ्चित् सर्पदंशयुक्तं जनं ग्रामजनाः सञ्जयस्य समीपम् आनीतवन्तः। सञ्जयः संशयेन एव मनसि मन्त्रं जपित्वा तस्य सर्पदंशयुक्तस्य स्कन्धे प्रहृतवान्। तस्मिन् किमपि चलनं न दृष्टम्। अनुक्षणं सञ्जयः तान् जनान् अहं कञ्चित् अपचारं कृतवान् अस्मि, अतः मम मन्त्रः न फलितः। कृपया एतम् अधुना एव नगरं प्रति नयन्तु। तत्र उत्तमाः वैद्याः सन्ति इति उक्तवान्। सञ्जयस्य मन्त्रशक्तिः नष्टा इति सर्वैः ज्ञातम्। सत्यवान् सञ्जयः अग्रे तस्य मन्त्रस्य प्रयोगं कदापि न कृतवान् एव। पूर्वं सम्पादितं यद् धनम् आसीत् तेनैव आनन्देन जीवनं कृतवान् सः। कथा समाप्ता।